श्रीकृष्ण त्वत्पदोपासनमभयतमं बद्धमित्यार्थदृष्टेः मर्त्यस्यात्तस्य मन्ये व्यपसरति भयं येन सर्वात्मनैव यत्तावत् त्वत्प्रणीतानिह भजनविधीन् आस्थितो मोहमार्गे धावन्नप्यावृताक्षः कलति न कुहचित् देवदेवाखिलात्मन् भूमन् कायेन वाचा मुहुरपि मनसा त्वत्बलप्रेरितात्मा यत् कुर्वे समस्तं दधिह परतरे त्वय्यसावर्पयामि जात्यापीह स्वभागः त्वयि निहितमनः कर्मवागिन्द्रियात्तप्राणो विश्वं पुनीते न तु विमुखमनाः त्वत्पदात् विप्रवर्यः भीतिर्नाम द्वितीयाद् भवति ननु मनः कल्पितं च द्वितीयं तेनैक्याप्याशशीलो हृदयमिह यदा शक्तिबुद्ध्या निरुन्द्या माया विद्धेतु तस्मिन् पुनरपि न तदापादि मायादिनातं तं त्वां भक्त्या महत्या सततमनुभजन् ईशभीतिं विजह्यां भक्तेरुत्पत्तिवृद्धि तव चरणजुषा सङ्गमेनैव पुंसाम् आसाद्ये पुण्यभाजां श्रियैव जगति श्रीमतां सङ्गमेन तत्सङ्गो देव भूयात् मम खलु सततं तन्मुखादुन्मिषद्भिः त्वन्माहात्म्यप्रकारैः भवति च सुदृढा भक्तिरुद्धूतपापा श्रेयो मार्गेषु भक्तावधिक बहुमतिर्जन्म कर्माणि भूयो गायन् क्षेमाणि नामान्यपि तदुभयद प्रधृतं प्रधृतात्मा उद्यद्दासः कदाचित् कुहचदभिरुदन् क्वापि गर्जन् प्रगायन् उन्मादीव प्रणृत्यन् अयि कुरु करुणां लोक आह्यश्चरेयं भूतान् एतानि भूतात्मकमपि सकलं पक्षिमत्स्यान् मृगादीन् मत्यान् मित्राणि शत्रूनपि अमितमतिः त्वन्मयान्यानमानि त्वत्सेवायां हि सिद्ध्येत् मम तव कृपया भक्तिदार्ढ्यं विरागः त्वत्तत्त्वस्यावबोधोऽपि च भुवनपते यत्नभेदं विनैव नो मुह्यन् सुदृढात्यै भवसरणि भवैः त्वन्निलीनाशयत्वाद् चिन्ता सादत्यशाली निमिषलवमपि त्वत्पदादप्रकम्बः इष्टानिष्टेषु तुष्टिव्यसनविरहितो मायि गत्वावबोधात् ज्योत्स्नाभिस्त्वन्नकेन्दोः अधिकशिशिरितेनात्मना सञ्चरेयं भूतेष्वेषु त्वदैक्यस्मृतिसमधिगतौ नादिगारोऽधुना चेत् त्वत्प्रेम त्वत्कमैत्री जडमदिषु कृपा वित्सु भूयातुपेक्षा अर्चायां वा समर्चा कुतुकमुरुदर श्रद्धया वर्धतां मे त्वत्संसेवी तदापि द्रुतमुपलभते भक्तलोकोत्तमत्वम् आवृत्य त्वत्स्वरूपं क्षितिजलमरुदात्यात्मना विक्षिपन्ति जीवान् भूयिष्ठकर्मावलिविवशगतीन् दुःखजाले क्षिपन्ति त्वन्मायामाभिभून्माम् अयि भुवनपते कल्पदे तत्प्रशान्त्यै त्वत्पादे भक्तिरेवेद्यवददै विभो सिद्धयोगी प्रबुद्धः दुःखान्यालोक्य जन्दुष्वलमुदितविवेकोऽहं
आचर्यवर्यात् लब्ध्वा त्वत्रूपतत्त्वं गुणचरितगदात् युद्भवद्भक्तिभूमा मायामेणां तरित्वा परमसुखमये त्वत्पदे मोदिता हे तस्यायं पूर्वरङ्गः पवनपुरपते नाशयाशेषरोगान् सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।